हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 21तमं दिनम्। अस्तु, गतकक्षायाः पुनस्मरणम्। अस्तु, अस्मिन् क्रमे अग्रिमं सूत्रं वर्तते। अग्रिमं सन्धिकार्यं भवति यान्तावान्तादेशसन्धिः इति। पुनः तत्र कानिचन कार्याणि, पुनः काचित् प्रक्रिया अपि भवति। यथा इकोनिचि इत्यत्र यनादेश सन्धिकार्ये कानिचन सोपानानि वयं दृष्टवन्तः। तद्वदेव पुनः यान्तावान्तादेशसन्धौ अपि कानिचन सोपानानि भवन्ति। वयं क्रमशः अद्य आरभामहे। प्रायशः अस्य अध्ययनमपि प्रायशः इतोपि कक्षाद्वयं प्रचलिष्यति इति अहं चिन्तयामि। पश्यामः। अस्तु, तत्र यान्तावान्तादेशसन्धौ तत्र प्रथमं सूत्रं भवति येचो यवायावः इति। येचो यवायावः इति सूत्रम्। एतत् सूत्रम् इकोनिचि सूत्रात् अग्रिमं सूत्रम्। इकोनिचि सूत्रं प्रथमं भवति, तस्मात् परं येचो यवायावः इति सूत्रं प्रवर्तते। तत्र पदच्छेदः, तत्र पदद्वयं भवति। येचः अयवायावः एवं पदद्वयं। येचः इति षष्ठी एकवचनम्, अयवायावः इति प्रथमा बहुवचनम्। अनन्तरं इको यनचि इत्यस्मात् पूर्वस्मात् सूत्रात् अचि इति पदम् अत्र अनुवर्तते। पुनः अधिकारः, संहितायाम् इति अधिकारः तत्र प्रवर्तते। पुनः सूत्रप्रकारः एतत् विधिसूत्रं वर्तते। पुनः अनुवृत्तिसहितं येचः अचि ऐ औ आय् आव् एवं अनुवृत्तिसहितं भवति। अत्र किं ज्ञायते? येचः षष्ठी एकवचनम्, अयवायावः इति प्रथमा बहुवचनम्। अत्र प्रथमा बहुवचनम्, अत्र प्रथमा विभक्त्या अस्ति इति कारणेन तत् कार्यं भवति। अत्र किं कार्यम्? आदेशकार्यम्। अत्र येचः इति षष्ठी एकवचनम्, अनिर्धारितषष्ठिः। तेन किं भवति? एतत् स्थानी भवति। एच् वर्णः स्थानी भवति। पुनः अयवायावः इति आदेशः भवति। एच् स्थाने अयवायावः भवति। कदा भवति? अचि परे, इत्युक्ते यत्र अच् वर्णात् पूर्वम् एच् वर्णः भवति तत्र एतत् कार्यं प्रवर्तते। अतः अच् इति परनिमित्तं। तेन किं भवति? एच् अच्। यत्र युगपत् भवति तत्र अयवायावः इति आदेशः भवति। अत्र एच् इति स्थाने, अच् इति परनिमित्तं, अयवायावः इति आदेशः। अत्र एच् इत्यनेन एच् इति प्रत्याहारः। तेन के वर्णाः गृह्यन्ते इति चेत् चत्वारः वर्णाः, एकारः, ऐकारः, ओकारः, औकारः। पुनः अच् इत्यनेन सर्वे स्वराः। अत्र पुनः अयवायावः इत्यत्र चत्वारः अवयवाः सन्ति। ऐ औ आय् आव् एवं चत्वारः अवयवाः। एते आदेशाः भवन्ति एच् वर्णस्य यदा एच् अच् अनयोः मध्ये संहिता भवति। एवम् अस्य सूत्रस्य अर्थः। यः संशयः दृष्टः पूर्वम् इकोनिचि प्रसङ्गे, तत्र कस्य इकोर्णस्य कः यणादेशः भवितुम् अर्हति इति प्रश्ने कृते तत्र स्थाने अन्तरतमः इत्यनेन सूत्रेण स्थानेन सदृशतमः वर्णः तत्र आदेशः भवितुम् अर्हति इति वयं दृष्टवन्तः। परन्तु अत्रापि सा एव समस्या अत्रापि भवति। एकारः, ऐकारः, ओकारः, औकारः। पुनः तत्र ए ऐ ओ औ, अत्र एच् इति वर्णः प्रत्ययः नास्ति, अप्रत्ययः। अतः किं भवति? अनुदित् सवर्णस्य च प्रत्ययः इत्यनेन अत्र एच् वर्णानामपि सवर्णग्रहणं भवति। अतः एकारः, ऐकारः, ओकारः, औकारः इति चेत् एकारनिर्देशेन एकारस्य सवर्णाः अपि तत्र गृह्यन्ते। तेन एकारस्य कति वर्णाः भवितुम् अर्हन्ति इति चेत् 12 वर्णाः भवितुम् अर्हन्ति। ऐकारस्य 12 वर्णाः, ओकारस्य 12 वर्णाः, औकारस्य 12 वर्णाः। एवम् अनेके वर्णाः तत्र एच् इत्यत्र भवन्ति। तद्वदेव अयवायावः इत्यत्र 4 अवयवाः सन्ति। इदानीं कस्य एच् वर्णस्य
कः अवयवः अथवा कः आदेशः तत्र भवितुम् अर्हति इति चेत् तर्हि तत्र स्थाने अन्तरतमः इति प्रयोक्तुं शक्यते वा इति चेत् तद् न शक्यते। यतः उदाहरणं स्थाने अन्तरतमः इत्यनेन किं ज्ञायते, यत्र यत्र स्थानसाम्यं कयोश्चित् वर्णयोः मध्ये भवति तत्र सादृश्यं वर्तते इति ज्ञातवन्तः। परन्तु अत्र पश्यामः चेत् अत्र 4 आदेशाः सन्ति। ते आदेशाः वर्णाः न सन्ति। अत्र एकः वर्णः नास्ति एकस्मिन् आदेशे। अत्र ऐ इत्यत्र वर्णद्वयम्, औ इत्यत्र वर्णद्वयम्, आय् आव् एवं तत्र वर्णसमुदायः वर्तते। तत्र एकः एव वर्णः नास्ति। तर्हि तत्र स्थानसाम्यं कर्तुं न शक्नुमः। अत्र अकारस्य कण्ठस्थानं, यकारस्य तालु, अकारस्य कण्ठ, वकारस्य दन्तोष्टम् एवं भिन्नभिन्नस्थानानि भवन्ति। तर्हि कथं तत्र व्यवहारः, कथं तत्र परिशीलनं क्रियते इति चेत् तत्र इतोपि एकं सूत्रम् अस्माभिः पठनीयं। तद् यथासङ्ख्यम् अनुदेशः समानाम् इति सूत्रम्। तेन किं बोध्यते इति चेत् एतत् वयम् अग्रे पश्यामः। अत्र तुल्यस्य क्षम्यतां स्थाने अन्तरतमः इत्यस्य प्रसक्तिः नास्ति। यतः अत्र वर्णादेशः नास्ति। यदि वर्णादेशः भवति चेत् तत्र स्थानेन तुल्यतमः वर्णः कः अस्ति इति ज्ञात्वा सः वर्णः तत्र आदेशः भवितुम् अर्हति। परन्तु अत्र वर्णादेशः नास्ति। अत्र वर्णसमुदायस्य आदेशः वर्तते इति कारणेन तत्र अपरं सूत्रं वयं स्वीकुर्मः, यथासङ्ख्यम् अनुदेशः समानाम् इति। इदानीं तत् सूत्रं पठित्वा पुनः अत्र एचो यवायावां वयं पठिष्यामः। अत्र यथासङ्ख्यम् अनुदेशः समानाम् इति सूत्रं। तत्र 3 पदानि भवन्ति। यथासङ्ख्यम् एतत् अव्ययम्, पुनः अनुदेशः इति प्रथमा एकवचनरूपं, पुनः समानाम् इति षष्ठी बहुवचनरूपम्। एतत् सूत्रं परिभाषासूत्रं भवति। अतः सम्पूर्णसूत्रं समानाम् अनुदेशः यथासङ्ख्यं भवति अथवा स्यात् इति अर्थः। कः अर्थः इति प्रतिपदार्थं पश्यामः। तत्र यथासङ्ख्यं, संख्याम् अनतिक्रम्य इति यथासङ्ख्यम्। अत्र अव्ययीभावसमासः। अतः कः अर्थः, यथाक्रमम्। अत्र क्रमः यथा अस्ति तथा स्वीकरणीयम् इति अर्थः। अत्र पुनः अनुदेशः इत्यत्र विधानम्। अत्र अनुदेशः इत्युक्ते तादृशं तत्र कार्यं भवति इति अनुदेशः। कुत्र भवति, समानसङ्ख्यायुक्तानां केषां, समानसङ्ख्यायुक्तानां गणानां मध्ये अनुदेशः विधानं यथाक्रमं भवति इति अर्थः। उदाहरणं, यत्र द्वयोः गणयोः मध्ये कश्चन सम्बन्धः वर्तते तथा किञ्चित् कार्यम् उक्तं भवति, तदानीं द्वयोः गणयोः अपि सदस्यानां संख्या यदा समाना भवति, तुल्या भवति, तदानीं यथाक्रमं तत्र कार्यं भवति। इत्युक्ते प्रथमगणस्य प्रथमः, द्वितीयगणस्य प्रथमः, प्रथमगणस्य द्वितीयः, द्वितीयगणस्य द्वितीयः, प्रथमगणस्य तृतीयः, द्वितीयगणस्य तृतीयः, एवं क्रमशः एकैकं स्वीकृत्य तत् कार्यं करणीयम् इति अस्य सूत्रस्य अर्थः। इत्युक्ते यत्र गणद्वयं भवति, गणे यत्र अनेके सदस्याः भवन्ति, तत्रापि द्वयोः गणयोः सदस्यानां संख्या तुल्या यत्र भवति, तत्र यत्किमपि कार्यम् उक्तं भवति चेत् तत् कार्यं क्रमशः यथा सदस्यं तत्र क्रमशः तत् कार्यं भवति। प्रथमस्य प्रथमः, द्वितीयस्य द्वितीयः, तृतीयस्य तृतीयः, एवं क्रमः भवति इति अस्य सूत्रस्य अर्थः। इदानीम् अत्र पश्यामः चेत् एच् इत्यत्र अयवायावः इति आदेशाः भवन्ति। तत्र एच् इत्यत्र 4 गणाः, 4 सन्ति। एकारः, ऐकारः, ओकारः, औकारः। यद्यपि एकारस्य 12 भेदाः सन्ति, वयम् एकारः इति एका जातिः वर्तते इति स्वीक्रियते। अतः तत्र 4 अवयवाः सन्ति। अत्रापि अयवायावः इत्यत्रापि 4 अवयवाः सन्ति। तेन
यथासङ्ख्यम् अनुदेशः समानाम् इत्यनेन प्रथमस्य प्रथमः, द्वितीयस्य द्वितीयः, तृतीयस्य तृतीयः, चतुर्थस्य चतुर्थः अपि आदेशः भवति इति ज्ञातव्यम्. अतः समसम्बन्धी विधिः यथासङ्ख्यं भवति स्यात् इति अत्र अर्थः. अतः एकारस्य यत्र एचो यवायावः इत्यस्य प्रसक्तिः भवति तत्र एकारस्य स्थाने अयादेशः, ऐकारस्य स्थाने अवादेशः, ओकारस्य स्थाने आयादेशः, औकारस्य स्थाने आवादेशः एवम् आदेशाः भवन्ति. एवम् अत्र आदेशः कः आदेशः भवति इति अत्र ज्ञायते. इदानीं साक्षात् उदाहरणानि वयं पश्यामः. अत्र शास्त्रे अस्माकं लघुसिद्धान्तकौमुद्यां 4 उदाहरणानि सन्ति. हरेः, विष्णवे, नायकः, पावकः. एतानि 4 उदाहरणानि सन्ति. क्रमशः पश्यामः. अत्र हरे प्लस् ये, तत्र पुनः तत्र पश्यामः चेत् एकार प्लस् एकारः, तत्र एकारः इति एच् वर्णः, पुनः द्वितीयः एकारः अच् वर्णः. अतः तत्र एचो यवायावः इत्यस्य प्रसक्तिः भवति. तेन प्रथम एकारस्य ऐ आदेशः भवति. अतः हरये इति रूपसिद्धिः भवति. अत्र चतुर्थविभक्ति रूपं हरिशब्दस्य चतुर्थविभक्तिरूपम् एतद् भवति. हरेः, आरिभ्याम्, अरिभ्यः एवं. तत्र हरेः इत्यस्य रूपसिद्धिः एतादृशं भवति. हरे प्लस् ए. अद् कथम् अत्र हरे प्लस् ए इति अत्र न आवश्यकम्. अत्र सुबन्धप्रकरणे ज्ञास्यते. अत्र हरे प्लस् ए इति स्थितौ एचो यवायावः इत्यस्य प्रसक्तौ तत्र यतः अच् इति परनिमित्तं वर्तते, पुनः प्रथम एकारस्य अयादेशे कृते हरेः इति रूपम्. पुनः अत्र विष्णु प्लस् ए इत्यत्रापि ओकारः एकारः, पुनः ओकारस्य अवादेशः, तेन विष्णवे एवं रूपसिद्धिः भवति. पुनः तृतीयम् उदाहरणं नै प्लस् अक, पुनः तत्र ऐकारः प्लस् अकारः, ऐकारः एच् वर्णः, अकारः अच् वर्णः, तत्रापि ऐकारस्य आय् आदेशः भवति. तेन नकार प्लस् आय् प्लस् अकार प्लस् ककार नायकः, नायक इति, नायकः इति प्रथमाविभक्ति एकवचनरूपं, नायक इति प्रातिपदिक व्युत्पत्तिः एतादृशं भवति. अत्र नी धातोः अक इति प्रत्यययोजनेन तत्र रूपसिद्धिः एतादृशं भवति. नायक इति प्रातिपदिकनिष्पत्तिः भवति. पुनः नायकः इति प्रथम एकवचनरूपं. तद्वदेव पौ प्लस् अक इत्यत्रापि औकारः अकारः, तत्र औकारः एच् वर्णः, अकारः अच् वर्णः, तेन औकारस्य आव् इति आदेशः, तेन पावक इति प्रातिपदिकसिद्धिः भवति. पुनः प्रथमाविभक्ति एकवचने पावकः इति रूपम्. अत्र पौ इति पु इति धातुः, पुनाति इति धातुः, तत्र कर्त्रार्थे अक प्रत्ययः भवति. तेन पौ प्लस् अक पावक इति प्रातिपदिकसिद्धिः भवति. अस्तु, एतानि 4 उदाहरणानि अस्माकं शास्त्रे, अस्माकं पुस्तके दत्तानि वर्तन्ते. इदानीं सरल उदाहरणानि कानिचन वयं पश्यामः. अत्र कटे उपविशति इत्यत्रापि कटयुपविशति एवं उदाहरणं भवति. पुनः गुरु इति इत्यत्र गुरविति एवं रूपं. पुनः तस्मै एतत् इत्यत्र तस्मा एतत् एतद् उदाहरणं. पुनः बालकौ आगतौ इत्यत्र बालकावगतौ एवम् उदाहरणानि भवन्ति. अस्तु, अत्र प्रश्नाः सन्ति वा? यदि प्रश्नाः न सन्ति भवन्तः अपि एकवारं किमपि उदाहरणं दातुं शक्नुवन्ति एचो यवायावः इत्यस्य. नमस्ते महोदय. नमस्ते. बालकः वदति सम्बोधना. अतः गुरुः इति पूर्वमेव गुरुः गुरो इति, बिकास् इति
विसर्गलोपः उकारदेशः तदनन्तरं गुरौ इति भवति वा भवति गुरुशब्दस्य सम्बोधनरूपं किम्? न गुरुः प्लस् पि गुरौ इति No. What is the Sambodhana form of Guru Shabda? Hey Guru, right? Hey Guru. That's the form here. Oh, Hey Guru iti, Guru iti. Astu. Yes. Tau agatau. Yes, that's correct. Tav agatau. नमस्ते महोदय माहेश्वरसूत्रेषु ए ओ ऐ औ चेव अस्ति अत्र Yeah, that's what I said. Okay, क्रियते in the first one. No. I think the first one is not correct actually. Here the 4 letters I have given, that should be swapped actually. Typo. In the typo error, yeah, right. But so it should. Explained is correct. So A O I O. That's a krama. So I have given like a regular Vardhamala krama. I have given it here. So that's the wrong thing. That is it. Yeah, you're right. In Maheshwara Sutra it is Aouch I Aung. Correct. No. Aong I ouch. Aung I Ouch. I ouch. Atra A-O I O. That's a krama. It's a typo. Yes, correct. Thank you for that. You have written it correctly, we understand. Yeah, thank you. अस्तु धन्यवादः वयं पुनः अग्रिमकक्षायां मिलिष्यामः